श्रीमान् वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि रंगेश विज्ञप्तिकरामयस्य चकारचक्रेशनुतिं निवृत्तये समाश्रये हंवरपूरणीम्यः तं कूरनारायणनामकं मुनिम् सौदर्शन्युज्जिहानादिशि विदिशि तिरस्कृत्य सावित्रमर्चिः बाह्याबाह्यान्धकारक्षतजगदगदङ्कारभुम्नास्वधाम्ना दोःकर्जोदूरगर्जद्विभुधरिपुवधूकण्ठवैकल्यकल्या ज्वालाजाज्वल्यमाना वितरतु भवतां वीप्सया भीप्सितानि प्रत्युद्यातं मयूकैर्नभसि दिनकृतः प्राप्तसेरं प्रभाभिः भूमौ स्तोमेरवीभिर्दिविवरिवसितं दीप्तिभिर्देवधाम्नां भूयस्यैभूतदेवः स्फुरतु सकलदिग्भ्रान्तसान्द्रस्फुलिङ्गं चाक्रं जाग्रत्प्रतापं त्रिभुवनविजयव्यग्रमुग्रं महस्तत् पूर्णे पूरैः सुधानां सुमहति लसतः सोमबिम्बालवाले बाहाशाकावरुद्धक्षितिगगणदिवश्चक्रराजद्रुमस्य ज्योतिश्चद्मा प्रवाणः प्रकटितः सुमनः सम्पदुत्तं स लक्ष्मीं पुष्णन्नाशामुकेषु प्रदिशतु भवतां सप्रकर्षं प्रहर्षम् आराधारात् सहस्रात् विसरति विमदक्षेपदक्षाद्यदक्षात् नाभेर्भास्वत्सनाभेर्निजविभवपरिच्छिन्न भूमेश्च नेमेः आं नायैरेककण्ठैस्तुतमहिममहो माधवीजस्य हेतेः तद्वो दिक्ष्वेधवानं चतसृषु चतुरः पुष्यतात् पूरुषार्थान् श्यामं धाम प्रसृत्या क्वचन भगवतः क्वापि बभ्रुः प्रकृत्या शुभ्रं शेषस्य भासा क्वचन मणिरुचा क्वापि मस्यैव रक्तम् नीलं श्रीनेत्रकान्त्या क्वचिदपि मिथुनस्यादिमस्येव चित्रा व्यातन्वानं वितानश्चिदमुपचिनुताच्छर्मवच्चक्रभानं शंसन्त्युन्मेटमुच्चोषितपरमहसो भास्वतः कैटभारेः इन्धे सन्ध्येव नक्तञ्जरविलयकरीजा जगद्वन्दनीजा बन्धूकच्चारबन्धुच्च विघटितघणच्छेदमेदस्विनी सा राधाङ्गी रश्मिभङ्गी प्रणुदतु भवतां प्रत्यहोत्थानमेनः साम्यं धूम्या प्रवृद्ध्या प्रकटयति नभस्तारकाजालकानि स्फौलिङ्गीं यान्ति कान्तिं दिशति यदुदये मेरुरङ्गारशङ्काम् अग्निर्मग्नार्चिरैक्यं भजति दिननिशावल्लभौ दुर्लभाभौ ज्वालावर्ताविवस्तप्रहरणपतिजं धामवस्तद्धिनोतु दृष्टे दिव्योमचक्रे विकचनवजपासन्निकाशे सकाशं स्वद्भाणुर्भाणुरेष स्फुटमिति कलयन्नागतो वेगतोऽस्य निष्टप्तो यैर्निवृत्तो विदुमिव सहसा स्पष्टुमद्यापि नेष्टे घर्मांशुं ते घटन्तामहितविघतरे भानवो भास्वरापः देवं हेमाद्रितुङ्गं पृथुभुजशिखरं बिभ्रतीं मध्यदेशे नाभिद्वीपाभिरामामरविपिनपतीं शेषशीर्षासनस्थां नेमिं पर्याज भूमिं दिनकलकिरणादृष्टसीमः परीत्य प्रीत्यैवश्चक्रवालाचलजिव विलसं नस्तु दिव्यास्त्ररश्मिः एकं लोकस्य चतुर्द्विविधमपनुदत्कर्मणं व्रत्रिनेत्रं दात्रर्थानां चतुर्णां गमयदरिगणं पञ्चतां षड्गुणाढ्यं सप्ताच्चिशोषिताष्टापदनपकिरणश्रेणिरज्जद्दशाशं पर्यस्याद्दशताङ्गावयवपरिमृढज्योतिरीतिसहस्रम् उच्छण्डे यच्छिखण्डे निबिडगति नभक्रोडमक्रोडतिद्याम् अभ्यस्य प्रौढतापग्लपितवपुरपो बिभ्रतीरभ्रपङ्क्तीः धत्ते शुष्यत्सुधोत्सो विधुरपमधुनः क्षौद्रकोशस्य साम्यं रक्षन्त्वस्तप्रभोस्ते रचत सुचरितव्यष्टयो घृष्टयो वः पद्मौघो दीर्घिकाम्बस्य पणिधरदटे गैरिकाम्बुः प्रतापः सिन्दूरं कुञ्जरानां दिशि दिशि गगणे सान्ध्यमेघप्रबन्धः पारावारे प्रवाळो वनभुवि च तथा प्रेक्ष्यमाणः प्रमुग्धैः साधिष्टं वप्रमोदं जनजदुजनजद्वेषिणस्तैष राशिः भानो भानोद्वितीरा स्फुरति कुमुदिनी मित्रते कुत्र तेजः तारास्तारादधीरोऽस्यनलन भवतः स्मैरभैरम्बदार्चिः शंशन्तीर्थं नमस्ताः यदुदयसमदे चक्रराजां शवस्ते युष्माकं प्रौढतापप्रभवभवगतापक्रमाय क्रमन्ताम् जग्द्वाकर्णेर्दूर्वाङ्कुरमरिसुदृशामक्षुषु सर्वधूनां
पीत्वा चाम्बश्चरन्त्य सुवृषमनुगता वल्लवेनादिमेन गावो वश्चक्रवर्तुः परममृतरसं प्रश्रुतानां दुघानाः ऋद्धिं स्वालोकलुप्त त्रिभुवनतमसस्सानुबन्धां ददन्ताम् सेनां सेनां मघोणो मघतिरणमुखे लम्भजं लम्भजन्ति उत्सेकोष्णालुदोष्णां प्रथमदिविषदामावलीर्यावलीढे विश्वं विश्वं वराद्यं रथपदधिपतेर्लीलया पालयन्ति वृद्धिः सादीधितीनां वृजिनमनुजनुर्मार्जयत्वार्जितं वः तप्तास्वेनोष्मणेव प्रतिबडवपुषा वस्त्रधारा दयन्ति प्राप्तेव क्षीबभावं प्रतिशतमसकृत्तन्वती घूर्णितानि वंशास्ति स्फोटशब्दं प्रकटयति पटोन्व्यापहन्त्याट्टहासान् भासावस्यन्दनागप्रभुसमुदयिनी स्पन्दतां चिन्तिताय देवैरासेव्यमाणो दनुजभटभुजा दण्डदर्पोष्पतप्तैः आशारोधोतिलङ्घी लुटदुटुपटली लक्षढिण्डीरपिण्डः रिङ्गज्वालातरङ्गत्रुटितरिपुतरुव्रातपातोऽग्रमार्गः चाक्रोवश्योचिरोघश्शमगेतुदुरितापह्नवं दाववह्निं भ्राम्यन्ती संशितानां भ्रमशमनकरीच्छन्नसूर्यप्रकाशा सूर्यालोकानुरूपा रूपहृदयतमस्कारिणी निस्तमस्का धारा सम्पादनी च प्रकटितदहना दीप्तिरस्त्रे शुतुर्वः चित्राभद्राज विद्रावितमिमतजना जायतामायताज निन्येवन्येव काशीदवशिकिजटिलज्योतिषायेन दाहं कृत्यावृत्या विलिल्ये शलभसुलभया यत्र चित्रप्रभावे रुद्रोऽप्यद्रेर्दुहित्रा सह गहनगुहां यद्भयादभ्यदासीत् विश्वाद्विश्वार्चितो वस्सुभमणिभृशं शौरिहेति प्रतापः उद्यन्बिम्बादुदारान्नयनजलहिमं मार्जगन्निर्झरीणाम् अज्ञानध्वान्तमूर्च्छाकरजनरजनीभञ्जनव्यञ्जिताध्वा न्यक्कुर्वाणोग्रहाणां स्फुरणमपहरन्नर्चिषः पावकीडाः चक्रे शार्कप्रकाशो दिशतु दश दिशो व्यश्नुवादं यशोवः वर्गस्य स्वर्गधाम्नामपि तनुजनुषां विग्रहं निग्रहीतुं दातुं सद्यो बलानां श्रियमतिशगिनीं भद्रपङ्गानुवृत्त्या योक्तुं ते दीप्यतेजाजुगपदपि पुरो भूतिमय्या प्रकृत्या सावोऽनुद्याद विद्यां द्युतिरमृतरसस्यन्दिनी स्यान्दनाङ्गी दाहं दाहं सपत्नान् समरभुविलसद्भस्मनावर्त्मनायान् क्रव्यादप्रेतभूताद्यभिलषितभुषा प्रीतकापालिकेन कङ्कालैः कालदौतं गिरिमिव कुरुते यस्वकीर्तेर्विहर्तुं दृष्टिः सान् दृष्टिकं वः सकलमुपणयत्वायुधाग्रेसरस्य दग्धानां दानवानां सभसितनिचयैः अस्थिभिः सर्वशुभ्रां पृथ्वीं कृत्वापि भूयो नवरुधिरझरी कौतुकं कौणपेभ्यः कुर्वाणं बाष्पपूरैः कुचटटगिसृणक्षालनैस्तद्वधूनां पापं पापच्यमाणं शमयतु भवतां शस्त्रराजस्य तेजः माघान्मोषं ललाटानलगिति मदनद्वेषिणाध्याजतेव स्रष्ट्रापोन्निद्रवासाम्बुजदलपटलप्लोषमुत्पश्यतेव वज्राग्निर्मास्मनाशं व्रजति चकितेनेव शक्रेण बद्धैः स्तोत्रैरस्त्रेश्वरस्य द्यतु दुरितशतं द्योतमाना द्युतिर्वहा शस्त्रास्त्रं शास्त्रवानां शलभकुचमिव ज्वालजालेलिहाना घोषैस्मैः क्षोभजन्ती विघटितभगवद्योगनिद्रान् समुद्रान् व्यूढोरप्रौढचारत्रुटितपटुरटत्कीकसक्षुण्णदैत्या नेमिः सौदर्शनीव श्रीजमतिशयिनीं दाशतादा शताब्दम् धाराचक्रस्य तारागणकनवितदिद्योतितद्युत्प्रचारा पारावाराम्बुपूरक्वथनपि शिनुतोत्तालपातालयात्रा गोत्राद्रिस्फोटशब्दप्रकटितवसुधामण्डली चण्डयाना पन्थानं वः प्रदिश्यात् प्रशमनकुशला पाप्मनामात्मनीनम् यात्रा यात्रातलोका प्रकटितवरुणत्रा समुद्रे समुद्रे सत्त्वा सत्त्वां सहोष्मा कृतसगुरगुरुस्पन्ददाना ददाना हानिं हानिन्दितानां जगति परिषदां दानवीनां नवीनां चक्रे चक्रे शनेमिः समुपहरतु सा सप्रभावप्रभावः यत्रामित्रान्दिदक्षौ प्रविशति बलिनो धामणिः सीमधाम्नि ग्रस्तापस्तापशीर्णैः प्रगुणितसिकतो मौक्तिकैः शौक्तिकेयैः राशिर्वारामपारां प्रकटयति पुनर्वैरिदाराश्रुपूरैः वृद्धिं निर्याति निर्यापयतु सदुरितान्यस्त्रराजप्रधिर्वः कक्ष्यात्तौल्येन कद्रूथनजपणिमणीन् कल्यदीपस्य युञ्जन् पातालान्तःप्रपातीनिखिलमपि तमस्वेन धाम्ना निगीर्य दैतेजप्रेरसीनां ममतिहृतिघृतप्रेयसाम्भूयसायः चक्राग्रीयाग्रदेशो दहतु विलसितं बह्वसां वंहसां वः
कृष्णाम्बोदस्य भूषा कृतनयन नयव्याहतिर्भार्गवस्य प्राप्तामावेदयन्ती प्रतिभटसुदृशामुद्भटाम् बाष्पवृष्टिम् निष्टप्ताष्टापदश्री सममरचमूगर्जितैरुज्जिघाना कीर्तिं वक्केतकीभिः प्रतिगतु सदृशीं चञ्चला चक्रधारा वप्राणां वेदनीं यः परिणतिमखिल श्लाघनीजां दधानः क्षुण्णां नक्षत्रमालां दिशि दिशि विकिरन् विद्युतातुल्यकक्ष्यः निर्याणेनोत्कटेन प्रकटयति नवं दानवारिप्रकर्षम् चक्राधीशस्य भद्रो वशयतु भवतां सप्रदिश्चित्तवृत्तिं नाकौकशत्तु जद्दु त्रुटन विघटितस्कन्दनीरन्धनिर्यन् अव्यक्रव्यास्रहव्यग्रसनरसलसज्ज्वालवह्निं दृष्ट्वा सांयुगीनं पुनरपि विदधत्याशिषो वीर्यवृद्ध्यै गीर्वाणा निर्वृणाणा वितरतु सचजं विष्णुहेतुप्रतिर्वः धन्वाध्वन्यस्य धारा सलिलमिव धनं दुर्गतस्यैव दृष्टिः जात्यन्धस्येव पङ्गोः पदविकृतिरिव प्रीणनी प्रेमभाजां पत्युर्माया क्रियाजां प्रकटपरिणतिर्विश्वरक्षाक्षमायां मायामायामिनीं वस्त्रुटयतु महती नेमिरस्त्रेश्वरस्य त्राणं याविष्टपानां वितरचितयजा कल्प्यते कामपूर्तिः नस्तातुं यत्पुरस्तात् प्रभवति कलया प्योषधीनामधीशः उन्मेषो जाति यस्या न समयनियतिं साश्रियं वः प्रदेयात् न्यकृत्यद्योदमाना त्रिपुरहरदृशं नेमिरस्त्रेश्वरस्य नक्षत्रक्षोदभूतिप्रकरविकिरणश्वेतिताशावकाशा जीर्णैः पर्णैरिवर्द्यां जलधरपटलैश्चूर्णितेरूर्नुवाणा आजावाजानवाजानतरिभुजनतारण्यमावर्तमाना नेमिर्वार्त्येव चाक्री प्रणुदत् भवतां संहतं पापतूलं क्षिप्त्वा नेपत्यशाटीमिव जलधकटां जिष्णुकोदण्डचित्रां तारापुञ्जं प्रसूणाञ्जलिमिव विपुले व्योमरङ्गे विकीर्य निर्वेदग्लानिचिन्द्रा प्रभृतिपरवशानन्तरा दानवेन्द्रान् नृत्यन्नानालयाड्यं नट इव तनुतां शर्मचक्रप्रधिर्वः दौर्गद्यप्रौढतापप्रतिभटविभवा वित्तधारा सृजन्ति गर्जन्ती चित्क्रियाभिर्ज्वलधनलशिकोद्दामसौदामनीका अव्याद्क्रव्याद्वधूटी नयनजलभरैर्दिक्षुणव्याननाव्यान् पुष्यन्ती सिन्धुपूरान् रथचरणपतेर्नेमिकादम्बनीवः सन्दोहं दानवानामजसमजमिवालम्ब्यजाज्ज्वल्यमाने वह्नावह्नायजुह्वत्रिदशपरिषदे स्वस्वभागप्रदायी स्तोत्रैर्ब्रह्मादिगीतैर्मुकरपरिसरं श्लाघ्यशस्त्रप्रयोगं प्रातः सङ्ग्रामसत्रं प्रधिरसुररिपोः प्रार्थितं प्रस्तुताम्बः उत्पातालातकल्पान्यसुरपरिषदामावह प्रार्थिनीनाम् अध्वानद्वावबोधक्षपणचनतमः क्षेददीपोपमानी त्रैलोक्यागारभारोद्वहणसह मणिस्तम्भसंवत्सकानि त्रायन्तामन्तिमायां विपदि सपदि वो राणि सौदर्शनानि ज्वालाजालप्रवालस्तभगितशिरसो नाभिमावालयन्त्यः सिक्ताक्ताम्बपूरैः सकलितवपुटां सात्रवाणीकिनीनां चक्राक्रीडप्ररूढाभुजगशयभुजोपघ्ननिघ्नप्रचाराः पुष्यन्तः कीर्तिपुष्पाण्यरकणकलताः प्रीतदेवः प्रसन्तां ज्वालाजालाब्धिमुद्रं क्षितिबलयमिव बिभ्रतीनेमि चक्रं नागेन्द्रस्येव नाभेः पणपरिषदिव प्रौढरत्नप्रकाशा दत्ताम्बोदुव्यहेतिर्मतिममरवितदिख्यातसाहस्रसङ्ख्या सङ्ख्यावत्सङ्गचित्तश्रवणहरगुणस्यन्दिसन्दर्भगर्भां ब्रह्मेशोपक्रमाणां बहुविधविपदक्षोदसम्मोदितानां सेवादिदेवतानां दनुजकुलरिपोः पिण्डिकाद्यङ्गभाजां तत्तद्वामान्तसीमाविभजनविधदेमानदण्डायमाना भूमानं भूयसावो दिशतु दशशति भास्वराणामराणां ज्वालाकल्लोलमालानिबिडपरिसरां नेमि वेलां दधाने पूर्वेणाक्रान्तमध्ये भुवनमयहविर्भोजिना पूरुषेण प्रस्फूर्ज्यप्राज्यरत्नेरसपतिजगधावेधमाने स्फुलिङ्गैः भद्रं वो विद्रुमाणां श्रियममरवितर्विस्तृताना विधत्तां नासीरस्वैरभग्नप्रतिबडरुधिरासारधारावसेकान् एकान्तस्मेरपद्मप्रकरसहतरच्छायया प्राप्य नाभ्या मुक्तानीवाङ्कुराणि स्फुरदनलशिकादर्शितप्राक्प्रवालान्यव्याघातेन भव्यं प्रददतु भवतां दिव्यहेतेररानि दावोल्कामण्डलीवद्रुमगणगहने बाणवस्येव वह्नेः ज्वालावृद्धिर्महाब्दौ प्रवयसि तमसि प्रातरर्कप्रभेव चक्रे जादानवानां हरकरटिघटा सङ्कटे जाघटीति
प्राज्यं सावः प्रदेयात् पदपरपरिषत् पद्मनाभायुधस्य तापाद्दैत्यप्रताता तपसमुपचितात्रायमाणं त्रिलोकीं लोलैर्ज्वालाकलापैः प्रकटयदपितश्चीनपट्टाञ्जलानि छत्राकारं शलाकारिवकणककृताः शौरिदोर्दण्डलग्नं भूयासिर्भूटयन्त्रो रसचरणमरस्फूर्तयः कीर्तये वः नाभिशालानिखातां नखनसमुचितां वैरिलक्ष्मीवशानां संयद्वारीहृतानां समनुविदधति काञ्चनानपङ्क्तिम् राज्या च प्राज्य दैत्यव्रज विजय महोत्तम्बितानां भुजानां तुल्या चक्रारमाला तुलयतु भवतां तूलवच्छत्रुलोकम् आनेमे चक्रवालात्विषयिव वितताः पिण्डिका चण्डदीप्तेः दीप्ता दीपाजिवारद्गहणरणतमी गाहिनः पूरुषस्य शानेरेकाजितानां रथचरणमये शत्रुशौण्डीर्यघेम्नां रेकाः प्रत्यग्लग्नारिव भुवनमरः श्रेणयः प्रीणयन्तु दीप्तैरस्तिप्रहोरैर्दलपति विदिते बाहुनालेन विष्णोः उद्यत्प्रद्योतनाभं प्रतिगति पुरुषं कर्णिकावर्णिकायां चूडालम्बेन मौलिं कलयति कमले चक्रणां नोपलक्ष्ये लक्ष्मीं स्पारामराणि प्रतिविदधतु वः केसरश्रीकराणि धातुस्यन्दैरमन्दैः कलुषितवपुडो निर्झराम्भप्रतापान् अर्चिष्मर्त्या स्वमूर्त्या रथचरणगिरेर्नेमिनाभीतटस्य व्याकुर्वाणारपङ्क्तिर्वितरतु विबुधा विस्तृतिं वित्तकोटीकोटीरच्छत्रपीटी कटककरिघटा चामरस्रग्विणीं वः ऐक्येन द्वादशानामशिशिरमघसां दर्शयन्ती प्रवृत्तिं दत्तस्वर्लोकलक्ष्म्यास्तिलकजिवमुखे पद्मरागद्रवेण देजाद्दैतेन दर्पक्षतिकर्णरणप्रीणिताम्बोजनाभिः नाभिर्नाभित्तमुर्व्या सुरपतिविभवः स्पर्शि गौदर्शनी वः शस्त्रश्यामे शताङ्गक्षितिभृतितरलैरुत्तरङ्गे तुरङ्गैः त्वङ्गन्मातङ्गणक्रे कुपितभटमुखच्छायमुग्धप्रवाले अस्तोकं प्रस्तुवाना प्रतिपटजलधोपाटबम्बाडवस्य श्रेयो वस्संविधत्तां शिखदुरितहरा श्रीधरास्त्रस्य नाभिः ज्वालाचूडालकालाणलचलनसमाडम्बरासां परायं यासावासाद्यमाद्यस्सुरसुभटभुजा स्फोटकोलाहलाड्यम् दैत्यारण्यं दहन्तीं विरचयति यशो भूतिशुभ्रां धरित्रीं सावश्चक्रस्य नक्रस्य दमृतितगजात्राजिनीनाभिरव्यात् विन्दन्ती सान्ध्यमर्चिर्विगलितवपुडः प्रत्यनीकस्य रक्तैः स्पायन्नक्षत्रराशिर्दिशि दिशि गणशः कीकसैः कीर्यमानैः नाकूकः पक्ष्मलाक्ष्मीनवमदहसितच्छायया चन्द्रपादान् राथाङ्गी विस्तृताणा रचयतु कुशलं पिण्डिकायामिनी वः निःसीमं निःसृताजा भुजधरणिधराधाटतः कैटभारेः आशाकूलङ्कहर्षे द्विरगितबलमहाम्बोधिमासादयन्त्याः चक्रज्वालापकाराश्चलदहरहरी मालिकादन्तुरायाः बिभ्रत्यावर्तभावं भ्रमयतु भुवने पिण्डिकावप्रशस्तिं पाणो कृत्वा हवाग्रे प्रतिबडविजयोपार्जितां वीरलक्ष्मीम् आनीतायास्ततोऽस्या स्वसविधमसुरद्वेषिणा पूरुषेण प्रासादं वासहेतोर्विरचितमरुणैर्रश्मिभिः सूचयन्ति नाभिर्वो निर्मिमीतां रथचरणपतेर्निर्वृतिं निर्विघातां डिण्डीरापाण्डुगण्डैररियुपतिमुखैः पिण्डिका कृष्णहेतेः उच्चण्डाश्रुप्रवरणैरुपरततिलकैर्रक्तशौण्डीर्यचर्या द्वित्रग्रामाधिपत्यद्रुहिणमदमशीद्दूषिताक्षक्षमाभृत् सेवाहेवाकपाकं शमयतु भवतां कर्मशर्म प्रतीपम् पर्याप्तामुन्नतिं या प्रथयति कमलं यातिरोभाव्यभाति सृष्टुश्रष्टेर्दवीयः कुवलयमहितं याभिभर्ति स्वरूपं भूम्ना स्वेनान्तरिक्तं कमलयति जया सा विचित्रा विधत्तां दैतेजारातिनाभिर्द्रविणपतिपतद्रोहिणीं सम्पदं वः वाणीवाङ्गैश्चतुर्भिः सदसि सुमनसां द्योदमानस्वरूपा वाह्वन्तस्तामुरारेरभिमतमखिलं श्रीरिवस्पर्शयन्ति दुर्गेवोग्राकृतिर्या त्रिभुवनजननस्थेम संहार्यधुर्या मर्यादालङ्घनं वः क्षपयतु महती हेति वर्यस्य नाभिः सरग्भिः सन्तानजाभिर्मधुरसमधुरस्यन्दसन्दोहिनीभिः पाटीरैः प्रौढचन्द्रातपचकसुषमालोपणैर्लेपणैश्च धूपैः कालागरूणामपि सुरसुदृशो विस्त्रमर्चासु यस्याः गन्धं रुन्दन्ति सावश्चिरमसुरभितो नाभिरव्यादभव्यात् अंहः संहृत्य दग्वा प्रतिजनिजनितं प्रौढसंसारवन्द्या दूराध्वन्यान् धन्यान् महति विनतिभिर्दामणिस्तापयन्ती
विश्रांतिं शाश्वतीं जानयति रमयतां चक्रराजस्य नाभिः संयन्मो मुह्यमान त्रितशरीपुदशा साक्षिणी साक्षिणी वः श्रुत्वा यन्नाम शब्दं श्रुतिपथकटुकं देवनक्रीडनेषु स्वर्वैरिस्वैरवत्यो भयविवशति यः कातरन्यस्तशाराः मन्दाक्षं यान्त्यमन्दं प्रतियुवति मुखैर्दर्शितोत्प्रासदर्पैः अक्षं सौदर्शनं तक्षपयतु भवता मेधमानां धनाजाम् न्यस्तस्कन्दं विशीर्णा प्रसवपरिकरं प्रत्तपत्रोपपर्दं संयद्वरिढाटुतरिढातुरखगपरिषत्पीतरक्तोदकासु अक्षं रक्षस्तरूणामशनिवदशनैरापतन्मूर्ध्नि मूर्ध्नि स्तातस्त्राधीशितुर्वः स्तभगितयशसे द्वेषिणां प्लोषणाय दीक्षां सङ्ग्रामसत्रेमगतिकृतवतो दीप्तिभिः संहताभिः जिह्वाले लप्ति जिह्वे दनुजकुलहविर्जुह्वतो नेमि जुह्वा वैकुण्ठास्त्रस्य कुण्डं महति विविलसत्पिण्डिका वेदि मध्ये दिश्याद्दिव्यर्दिदेश्यं पदमिग भवतामक्षतोन्मेषमक्षं तुङ्गाद्दोरदृशृङ्गाद्दनुजविजयिनः स्पष्टतानोद्यमानां शत्रुस्तम्बेरमानां शिरसि निपततस्तन्दमुक्तास्ति पुञ्जे रक्तैरव्यक्तमूर्तेर्विदलनगलितैर्व्यक्तवीराजितर्धेः हर्यक्षस्यारिभङ्गं जनयतु जगतामीडितं क्रीडितं वः उन्मीलत्पद्मरागं कटकमिव धृतं बाहुनायन्मुरारेः दीप्तान् रश्मीन् दधानं नयनमिव यदुत्तारकं विष्टपस्य चक्रे शार्कस्य यद्वा परिधिरभिदधद्दैत्यहत्यामिव द्राक् अक्षं पक्षे पतित्वा परिगणयतु वस्तद्रदिष्टां प्रतिष्ठां क्रीडत्प्राक्रोडदंष्ट्राहतिदलितहिरण्याक्षवक्षः कवाटप्रादुर्भूत प्रभूतक्षतजसमुदितारण्यमुद्रं समुद्रम् उन्मीलत्किंशुकाभैरुपहततमितैरंशुभिः संशशग्नीम् अक्षं चक्रस्य दद्दामकशतशमनं दाशुषीं शेमुषीं वः पद्मोल्लासप्रदं यज्जनयति जगती मेघमाणप्रबोधां यस्यच्छाया समानालसति परिसरे रोहिणी तारकाग्र्या नानाहेत्युन्नतत्त्वं प्रकटयति च यत्प्राप्तकृष्णप्रयाणम् त्रेदाभिन्नस्य दाम्नः समुदय इव तत्पातु वश्चक्रमक्षं शोचिर्भिः पद्मरागद्रवसमसुषमैः शोभमानावकाशं प्रत्यग्राशोकरागप्रतिभटवपुषा भूषितं पूरुषेण अन्तःस्वच्छन्दमग्नोत्थितभृगुतनयं क्षत्रियाणां क्षतानाम् आरब्धं शोणितोघैः सर इव भवतो दिव्यहेत्यक्षमव्यात् मत्तानामिन्द्रियाणां कृतविषयमहाकाणनक्रीडनानां सृष्टं चक्रेश्वरेण ग्रहणधिषणया वारिवद्धारणानां गम्भीरं यन्त्रगर्दं कमपि कृतद्विजो मन्वतेजत्प्रतेजात् अस्थूलां संविदं वस्त्रिजगतमबिलस्थूललक्षं तदक्षं प्राणादीन् संनियम्य प्रणिहितमनसां योगनामन्तरङ्गे तुङ्गं संकोच्चरूपं विरचितहराकाशकृच्छ्रासिकेन प्राप्तं यत्पूरुषेण स्वरमहिमसदृशं दामकामप्रदं वः भूयात्तद्भूर्भुवस्वस्त्रयपरिवसितं पुष्कराक्षायुधाक्षं विद्वान्वीद्रेण धाम्नाचरणनखभुवा बद्धवासस्य मध्ये चक्राध्यक्षस्य बिभ्रत्परिहसितजपा पुष्पकोशान् प्रकाशान् शुभ्रैरभ्रैरदभ्रैः शरदि तत इतो व्योम विभ्राजमानं प्रातस्तादित्यरोचिस्ततमिव भवतः पातु राथाङ्गमक्षम् श्रीवाणी वाङ्मृडान्यो विदधति भजनं शक्तयो यस्य दिक्षु प्राहव्यूहं यदाद्यं प्रथममपि गुणं भारती पाञ्चरात्री घोरां शान्तां च मूर्तिं प्रथयति पुरुषः प्राक्तनः प्रार्थनाभिः भक्तानां यस्य मध्ये दिशतु तदनघामक्षमध्यक्षतां वः रक्षः पक्षेण रक्षक्षतममरगणं लक्ष्यवैलक्ष्यमाजौ लक्ष्मीमक्षीयमाणं बलमथनभुजे वज्रशिक्षाणपेक्षे निक्षिप्य क्षिप्रमध्यक्षयति जगति यद्दक्षतां दिव्यहेतेः अक्षामामक्षमां तक्षपयतु भवताम् अक्षजिल्लक्षमक्षम् ज्योतिश्चूडालमौळिस्त्रिणयणवदनाषोडशोत्तुङ्गबाहुः प्रत्यालीढेन तिष्ठन् प्रणवशशधरा धार षट्कोणवर्ती निःसीमेन स्वधाम्ना निखिलमपि जगत्क्षेमवन्निर्मिमाणः भूयात्सौदर्शनो वः प्रतिभटपरुषः पूरुषः पौरुषाय वाणी पौराणिकीरं प्रथयति महितं प्रेक्षणं कैटभारेः शक्तिर्यस्तेषु दंष्ट्रानखपरशुमुखव्यापिनी तद्विभूत्यां कर्तुं यस्तत्त्वबोधो न निशितमतिभिर्नारदाद्यैश्च शक्यः दैवीं वो मानुषीं च क्षिपतु सविपदं दुस्तरामस्त्रराजः
रूढ़स्तारालवाले रुचित जलचय श्यामलै शस्त्रजालैः ज्वालाभिः सप्रवाल प्रकटित कुसुमो बद्ध संघै स्फुलिंगैः प्राप्तानां पादमूलं प्रकृति मधुरजाच्छाज जातापहृद्वः दत्तामुद्दोः प्रकाण्डः फलमभिलषितं विष्णु संकल्प वृक्षः धाम्नामैरम्मदानां निचयमिव शिरस्ताजिनां द्वादशानां मार्तांडानां समूढं महदिव बहुलां रत्नभासामिवर्धिम् अर्चिस्संघातमेकीकृतमिव शिखिनां बाडवाग्रेसरानां शङ्कन्ते यस्य रूपं स भवतु भवतां तेजसे चक्रराजः उग्रं पश्याक्षमुद्यद्भ्रुकुटिसमकुटं कुण्डलिस्पष्टदंष्ट्रं चण्डास्त्रैर्बाहुदण्डैर्लसदनलसमक्षौमलक्षोरुकाण्डम् प्रत्यालीडस्तपादं प्रसिगतु भवतां पालनव्यग्रमग्रे चक्रेशोकालकाले ऋतबटविकटाटोपलोपायरूपं चक्रं कुन्तं कृपाणं परशुकुतमहावङ्कुशं दण्डशक्ति शङ्खं कोदण्डपाशौ हलमुशलगदा वज्रशूलांश्च हेतीन् दोर्भिः सव्यापसव्यैर्दददतुलबलस्तम्बितारातिदर्पैः व्यूहस्तेजोऽभिमानी नरकविदिगिनो जृम्भतां सम्पदेवः पीतं केशेरिपोरप्यसृजिरथपते संशितेऽप्युत्कटाक्षं चन्द्राधःकारियन्त्रे वपुषितलने मण्डले च स्वराङ्कं हस्ते वक्त्रे च हेतिस्तभगितमसमं लोचने मोचने च स्तातस्तोकाय धाम्ने सुरवरपरिषत्सेवितं दैवतं वः चित्राकारैः स्वचारैर्मितसकलजगज्जागरूकप्रतापः मन्त्रं तन्त्राणुरूपं मनसि कलयतो मानयन्नात्मगुह्यान् पञ्चाङ्गस्फूर्तिनिर्वर्तितरिपुविजयो धामषण्णां गुणानां लक्ष्मीं राजासनस्थो वितरतु भवतां पूरुषश्चक्रवर्ती अक्षावृत्ता प्रमालान्यरविवरलुटच्छन्द्रचन्द्रद्युतीनि ज्वालाजालावलीडस्फुरदुटुपटली पाण्डुदिङ्मण्डलानि चक्रान्ताक्रान्तचक्राचलचलितमही चक्रवालार्थशेषाणि अस्त्रग्रामाग्रिमस्य प्रददतु भवतां प्रार्थितं प्रस्थितानि शूलं त्यक्तात्मशीलं श्रीनिरणुघगृणिः पट्टिशस्पष्टसादः शक्तिशालीनशक्तिः कुलिशमकुशलं कुण्टधारः कुटारः दण्डश्चण्डत्वशून्यो भवति तनुधनुर्यत्पुरस्तात्सवस्तात् ग्रस्ताशेषास्त्रगर्वो रथचरणपतिः कर्मणे शार्मणाय क्षुण्णाजानेजबृन्दं क्षुभितरतगणं सन्नसान्नाह्ययूथं क्ष्वेलासंरम्भहेलाकलकलविकलत्पूर्वगीर्वाणगर्वं कुर्वाणः साम्परारं रथचरणपतिस्तेजसीं वप्रशस्तिं दुग्धां दुग्धाब्दिभासं वरविवशशुनासीरनासीरवर्ती दृह्यद्दोश्यालिमालिप्रहरणरभसोत्तानि ते वैनतेजे विद्रादिद्राक्प्रयुक्तः प्रथनभुवि परावर्तमानेन वर्ता निर्जित्य प्रत्यनीकं निरवधिकचरद्वास्तिकाश्वीयरथ्यं पथ्यं विश्वस्य दाश्वान् प्रतयतु भवतो हेतिरिन्द्राणुजस्य नन्दिन्यानन्दशून्ये गलति गणपतौ व्याकुले बाहुलेजे चण्डे चाकित्यकुण्डे प्रमथपरिषदि प्राप्तवत्यां प्रमाथम् उच्छिद्याजो बलिष्टं बलजभुजबलं यो ददावादिभिक्षोः भिक्षां तत्प्राणरूपां स भवद कुशलं कृष्णहेतिः क्षिणोतु रक्तोघाव्यक्तमुक्ता पललुलितललद्वीचिवृद्धौ महाब्धौ सन्ध्यासम्बन्धतारा जलधरशबलाकाशनीकाशकान्तौ गम्भीरारम्भमम्बश्चरमसुरकुलं वेदविघ्नं विविघ्नन् निर्विघ्नं वप्रसूतां व्यपगतविपदं सम्पदं चक्रराजः काशीविप्लोषचैद्यक्षपणधरनिजध्वंससूर्यापिधानग्राहद्वेदात्वमालित्रुटन मुखकथा वस्तुसत्कीर्तिगाथाः गीयन्ते किन्नरीभिः कनकगिरिगुहागेहिनीभिर्यदीयाः देयाद्दैतेयवेरी स सकलभुवनश्लाघनीयां श्रियं वः नानावर्णान् विवृण्वन् विरचितभुवनानुग्रहान् विग्रहान्यः चक्रेष्वष्टासुमृष्टासुरवरतरुणी कण्टकस्तूरिकेषु आताराधर्णमालावधिषु वसति यः पूरुषो वत्सदेजात् व्यध्वै उद्धूतसत्त्वैरुपहितमखिभिर्भान्तमध्वान्तवर्ती द्वात्रिंशत् षोडशाष्टप्रभृतिपुतुभुजस्फूर्तिभिर्मूर्तिभेदैः कालाद्ये चक्रषट्के प्रकटितविभवः पञ्चकृत्यानुरूपम् अर्थानामर्तितानामहरहरखिलं निर्विलम्बैर्विलम्बैः कुर्वाणो भक्तवर्गं कुशलिनमवतादायुधघ्रामणीर्वः
कोणैरर्णैः सरोजैरपि कविशगुणैः षड्भिरुद्भिर्न शोभे श्रीवाणी पूर्विकाभिर्दधति विकसतः शक्तिभिः केशवादीन् तारान्ते भूपुरादौ रथ चरण गदा शार्ङ्ग खड्गाङ्किताशे यन्त्रे तन्त्रे दिते वहा स्फुरतु कृतपदं लक्ष्म लक्ष्मी सखस्य दंष्ट्राक्रान्त्याकडारे कपटकिति तनोः कैटभारे रथस्तात् ऊर्ध्वं हासेन विद्धे नरहरि वपुषो मण्डले वासवीरे प्राक् प्रत्यक्सान्द्यसान्द्रच्च विभरभरिते व्योम्नि विद्योतमानः दैतेजोत्पातशंसीरविरिवरहयत्वस्त्रराजोरुजं वः कोणे क्वापि स्थितोऽपि त्रिभुवनवि ततश्चन्द्रधामाभिरूक्षः रुक्मश्चायोऽपि कृष्णाकृतिरणलमयोऽप्याश्रितत्राणकारी धारासारोऽपि दीप्तो दिनकररुचिरोऽप्युल्लसात् तारकश्रीः चक्रेशश्चित्रभूमा वितरतु विमतस्त्रासनं शासनं वः शुक्लशक्रस्तवस्ते सहदघनकलाङ्कालतेजं नकालः किं वो रक्षांसि रक्षा तव फलतु पते जातसां पातसेवा वाजो हृद्योऽसि भर्दुर्त्यज धनधमदं सेव्यतां त्र्यम्बकेति प्राहुर्यद्यन्त्रपालाः सदनुज विजयी हन्तु सन्त्रालुतां वः गायत्र्यर्नारचक्रे प्रथममनुसखस्मेरपत्रारविन्दे बिम्बं वह्ने त्रिकोणं वहति जयि जयाद्यष्टशक्तौ निषण्णा शोकं वो शोकमूले पतसविधले सद्भीम भीमाक्षभीमा पुंसो दिव्यास्त्रधामा पुरुटहरिमयी मूर्तिरस्य त्वपूर्वा पाश्चात्याशोकपुष्पप्रकरणिपतितैः प्राप्तरागं परागैः सन्ध्यारोचिः सगन्धैः स्वपद दशधरं प्रेक्षतारानुषक्तं पद्मानाबद्धकोशानिवसुरनिवहैरञ्जलीन् कल्प्यमानान् चक्रादीशोऽभिनन्दन् प्रतिशतु सदृशीमुत्तमश्लोकतां वः रक्ताशोकस्य वेदस्य च विहितपदं प्राप्तशाकस्य मूले चक्रैरस्त्रैस्तदाद्यैरपि महितचतुर्दिश्चतुर्बाहुदण्डम् आसीनं भासमानं स्थितमपि भयतत्रायतां तत्त्वमेकं पश्चात्पूर्वत्र भागे स्फुटनरहरिता मानुषं जानुषाद्वः प्राणे दत्तप्रयाणे मुषितदिशि दृशि त्यक्तसारे शरीरे मत्यां व्यामोहमत्यां सतमसि मनसि व्याहते व्याहृते च चक्रान्तर्वर्तिमृत्युर्प्रतिभयमुभयाकारचित्रं पवित्रं तेजस्तत्तिष्ठतां वस्त्रिदशकुलधनं स्त्रीक्षणं तीक्ष्णदंष्ट्रम् यस्मिन् विन्यस्य भारं विजयनि जगतां जङ्गमस्थावराणां लक्ष्मीनारायणाख्यं मिथुनमनुभवत्यत्युदारान् विकारान् आरोग्यं भूतिमायुः कृतमिह बहुणा यद्यदास्थापदं वः तत्तत्सद्यः समस्तं दिशतु सपुरुषो दिव्यहेत्यक्षवर्ती यस्मिन् विन्यस्य भारं विजयनि जगतां जङ्गमस्थावराणां लक्ष्मीनारायणाख्यं मिथुनमनुभवत्यत्युदारान् विकारान् आरोग्यं भूतिमायुः कृतमिह बहुणा यद्यदास्थापदं वः तत्तत्सद्यः समस्तं दिशतु सपुरुषो दिव्यहेत्यक्षवर्ती पद्यानां तत्त्वविद्याद्यमणिगिरिशवीद्यङ्गसङ्ख्याधराणाम् अर्चिष्यङ्गेषु नेम्यादिषु च परमतः पुंसि षड्विंशतेश्च सङ्घैः सोदर्शनं यः पठति कृतमृदं कूरनारायणेन स्तोत्रं निर्विष्टभोगो भजति स परमां चक्रसायुज्यलक्ष्मीं पद्यानां तत्त्वविद्याद्यमणिगिरिशवीद्यङ्गसङ्ख्याधराणाम् अर्चिष्यङ्गेषु नेम्यादिषु च परमतः पुंसि षड्विंशतेश्च सङ्घैः सोदर्शनं यः पठति कृतमृदं कूरनारायणेन स्तोत्रं निर्विष्टभोगो भजति स परमां चक्रसायुज्यलक्ष्मीं कवितार्किकसिंहायकल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। शङ्कं चक्रं च चापं परशुमसिमिषुं शूलपाशाङ्कुशास्त्रं बिभ्राणं वज्रखेटौ हलमुसलगदा कुन्तमद्युग्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषं ध्यायेत् षट्कोणसंस्थं सकलरिपुजनप्राणसंहारचक्रम्। मस्तकं मे सहस्रारः पालं पातु सुदर्शनः भ्रुवौ मे चक्ररात् पातु नेत्रे द्वेर्केन्दुलोचनः कर्णौ वेदस्तुतः पातु घ्राणं मे सुविभीषणः।
महादीप्त कपोलौ मे अष्टौ रुद्रवरप्रदः दन्तान् पातु जगद्वन्द्यः रसनां मम सर्वदा सर्वविद्यार्णवः पातु गिरं वागीश्वरो मम वीरसिंहो मुखं पातु शिबुकं भक्तवत्सलः सर्वदा पातु कंठं मे मेघगम्भीरनिस्वनः मम स्कन्धयुगं पातु धराभारापहारकः बाणासुरभुजारण्यदावाग्निः पातु मे भुजौ कालनेमिश्चिरश्चेत्या पातु मे कूर्परद्वयं करौ दिव्यायुधः पातु नखान् वज्रनखोपमः कुक्षिं पातु महाशूरस्तनौ शत्रुनिषूदनः पातु मे हृदयं भक्तजनानन्दश्च सर्वदा सर्वशास्त्रार्थसद्भूतिहेतुः पातूदरं मम पक्षः पातु महाधारो दिवि दानवमर्दनः पार्श्वौ मे पातु दीनार्थः शरणागतवत्सलः सर्वदा पृष्ठदेशं मे देवानामभयप्रदः नाभिं षट्कोणधामा मे पातु घण्टारवः कटिम् आदिमूलः पुमान् पातु गुह्यदेशं निरन्तरम् ऊरू पातु महाशूरो जानुनी भीमविक्रमः जङ्घे पातु महावेगो गुल्पो पातु महाबलः पादौ पातु सदा श्रीदो ब्रह्माद्यैरभिवन्दितः पातु पादतलद्वन्द्वं विश्वभारो निरन्तरं सुदर्शननृसिंहो मे शरीरं पातु सर्वदा मम सर्वाङ्गरोमाणि ज्वालाकेशस्य रक्षतु मम सर्वाङ्गकान्तिं वै कल्पान्ताग्निसमप्रभः अन्तर्बहिश्च मे पातु विश्वात्मा विश्वतो मुखः रक्षाहीनं च जत्स्थानं प्रचण्डस्तत्र रक्षतु सर्वतो दिक्षु मे पातु ज्वालाशतपरीवृतः त्रिणेमिः पातु मे प्राणान् भ्रातॄन् पात्वणलद्युतिः भार्यां लक्ष्मीसखः पातु पुत्रान् पातु सुदर्शनः श्रीकरो मे श्रियः पातु बन्धून् पातु बलाधिकः गोपांश्चैव पशून् पातु सहस्रारधरः सदा क्षेत्रं विश्वम्बरः पातु मित्रं पात्वघनाशनः दिवारात्रौ च मां पातु अहिर्बुध्न्यवरप्रदः षोडशोत्तुङ्गबाहुस्तु पातु मे राजसम्मुखं वैरिविद्वेषसङ्घेतु सङ्ग्रामे शत्रुसूदनः अवान्तरा अबाधाश्च त्रासयेत्सार्वकालिकम् आधिव्याधिमहाव्याधिमध्यतोपद्रवेऽपि च अपमृत्युमहामृत्यू नाशयेच्चक्रनायकः परप्रयुक्तमन्त्रांश्च जन्ततन्त्रविभञ्जनः सुदर्शनोऽयमस्माकं दुर्दर्शदुःखनाशनः सर्वसम्पत्प्रदातापां चक्रराजो निरन्तरं जपं पातु जगद्वन्द्यो मानसामक्षयप्रदः प्रमादांश्चास्त्रधामासौ ज्ञानं रक्षतु सर्वदा अणिमादिमहैश्वर्यं पातु साम्राज्यसिद्धिदः त्रियज्ज्वालाग्निरूपश्च नष्टराज्यार्थदो मम राज्यं पातु सहस्रारः पादातिं पातु चाच्युतः चतुरङ्गबलस्तोमं रक्षत्वं चक्रभावन ज्योतिर्मयश्चक्रराजः सर्वान् वरुणरक्षकः अखण्डमण्डितः पातु परचक्रापहारकः त्रिविक्रमश्चक्रराजः पातु धैर्यं सदा मम नभो दशदिशव्याप्तिकीर्तिं पातु सुदर्शनः आयुर्बलं धृतिं पातु लोकत्रयभयापहः सुधामण्डलसंविष्टो मायापञ्चसुशीतलः राजद्वारे सभामध्ये पातु मां चण्डविक्रमः पूर्वे सुदर्शनः पातु आग्नेये पातु चक्रराट् याम्ये रथाङ्गकः पातु त्रिणेमिः पातु नैऋते लोकत्रयप्रभाकारज्वालो रक्षतु पश्चिमे षट्कोणः पातु वायव्ये ह्यस्त्रराजोत्तरां दिशम् ऐशान्यां चक्रराट् पातु मध्ये भ्रूचक्रचक्रिणः अनन्तादित्यसङ्कासक्ष्मान्तरिक्षौ च पातु मे सर्वतो दिक्षु मे पातु ज्वालासाहस्रसंवृतः एवं सर्वत्र संरक्ष सर्वदा सर्वरूपवान् सकारः पृथिवी ज्ञेयो हकारो अप उच्यते स्राकारो वाजुरुक्तश्च रकारोऽम्बर उच्यते हुङ्कारमग्निरित्याहुः फट्कारं सूर्यरूपकं स्वाहाकारं यसेन्मूर्ध्नि पीतरक्तसुवर्णकं सकारं नासिकायां तु हकारं वदनेन्यसेत् सराकारं हृदये चैव सृष्टिसंहारकारणं रकारं विन्यसेद्गुह्ये हुङ्कारं जाणुदेशके फकारं कुल्पदेशे तु टकारं पादयोर्न्यसेत् सर्वाणि चैव वर्णानि जप्याप्यङ्गुलिपर्वसु
क्षिप्रम सौदर्शनम चक्रम ज्वाला बालातिभीषणम सर्वदैत्य प्रशमनम कुरु देव वराच्युत सुदर्शन महाज्वाल छिंधि छिंधि सुवेदना परजंत्रम च तंत्रम च छिंधि मंत्रौषधादिकम सुदर्शन महाचक्र गोविंदस्य कराजुध सूक्ष्माधार महावेग छिंधि छिंधि सुभैरव छिंधिपातम च लूतम च छिंधि घोरम महद्विषम इति सौदर्शनम दिव्यम कवचम सर्वकामदम सर्वबाधा प्रशमनम सर्वव्याधि विनाशनम सर्वशत्रुक्षयकरम सर्वमंगलदायकम त्रिसंध्यम विजयम ऋणाम सर्वदा विजयप्रदम सर्वपाप प्रशमनम भोगमोक्षैक साधनम परातरुत्थाय भूभक्त्या पठेदेतत् सदाडरः तस्य सर्वेषु कालेषु विघ्नः क्वापि न जायते यक्षराक्षत वेताल भैरवाश्च विनायकाः डाकिनी शाकिनी ज्येष्ठा निद्रा बालग्रहादयः भूतप्रेतपिशाचाद्याः अन्ये दुष्टग्रहा अपि कवचस्यास्य जप्तारं दृष्टमात्रेण तेऽखिलाः पलायन्ते यथा नागाः पक्षिराजस्य दर्शनात् अस्यारुतं पुरश्चर्यं दशांशं तिलतर्पणं हवनं तर्पणं चैव तर्पणं गन्धवारिणा पुष्पाञ्जलिर्दशांशं च मिष्टान्नं सघृतप्लुतं चतुर्विंशद्विजा भोज्या वैष्णवापेरपारगाः पंच संस्कार संपन्नाः ततः कार्याणि साधरेत् पिन्यस्यां गेष्विदं धीरो युद्धार्थं योऽपि गच्छति रणे जित्वाखिलान् शत्रून् विजयी भवति ध्रुवं मन्त्रिताम्बुत्रिवारं वा पिबेत् सप्तदिनावधि व्याधय प्रविनश्यन्ति सकलाः कुक्षिसम्भवाः मुखप्रक्षालने नेत्रनासिको रोगनाशनं बीतानामभिषेकं च महाभजनिवारणं सप्ताभिमन्त्रितानेन तुलसीमूलमृत्तिका लेपान् नश्यन्ति ते रोगाः सद्यः कुष्ठादयोऽखिलाः ललाटे तिलकं स्त्रीणां मोहनं सर्ववश्यकृत् परेषां मन्त्रयन्त्राणि तन्त्राण्यपि विनाशकृत् व्याळसर्पादि सर्वेषां विषापहरणं परं सौवर्णे राजदेवापि पूर्जे ताम्रादिकेऽपि वा लिखित्वा त्वर्चयेत् भक्त्या स श्रीमान् भवति ध्रुवम् बहुणा किमिहोक्तेन यद्यद्वाञ्छति यो नरः सकलं प्राप्नुयादस्य कवचस्य प्रसादतः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि प्रतिभटश्रेणिभीषण वरगुणस्तोमभूषण जनिभयस्थानतारण जगदवस्थानकारण निखिलदुष्कर्मकर्षण निगमसद्धर्मदर्शन जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन प्रतिभटश्रेणिभीषण वरगुणस्तोमभूषण जनिभयस्थानतारण जगदवस्थानकारण निखिलदुष्कर्मकर्षण निगमतद्धर्मदर्शन जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन शुभजगद्रूपमण्डन सुरगणत्रासखण्डन शतमकब्रह्मवन्दिता शतपथब्रह्मनन्दिता रथितविद्वत्सपक्षिता भजदहिर्भुज्ञलक्षिता जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन स्फुटतटिज्ज्वालपिञ्जर पृथुतरज्ज्वालपञ्जर परिगतप्रत्नविग्रह परिमितप्रज्ञदुर्ग्रह परहरणग्राममण्डिता परिजनत्राणपण्डिता जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन निजपदप्रीतसद्गण निरुपधिस्पीतषड्गुण निगमनिर्व्यूढवैभव निजपरव्यूहवैभव हरिहजद्वेषिधारण हरपुरप्लोषकारण जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन धनुजविस्तारकर्तन जनितमिश्राविकर्तन धनुजविद्यानिकर्तन भजदविद्यानिवर्तन अमरदृष्टस्वविक्रम समरजुष्टभ्रमिक्रम जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन प्रतिमुखालीटबन्धुर
ऋतुमहाहेति दन्तुरा विकटमाया बहिष्कृता विविधमाला परिष्कृता ऋतुमहायन्त्रतन्त्रिता दृढतया तन्त्रयन्त्रिता जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन महितसम्पत्सदक्षरा विहितसम्पत्षडक्षरा षडरचक्रप्रतिष्ठिता सकलतत्त्वप्रतिष्ठिता विविधसङ्कल्पकल्पका विबुधसङ्कल्पकल्पका जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन भुवननेत्रत्रयीमजा सवनतेजस्त्रयीमजा निरवधिस्वादुचिन्मजा निखिलशक्ते जगन्मजा अमितविश्वक्रियामया शमितविश्वग्भजामया जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन भुवननेत्रत्रयीमजा सवनतेजस्त्रयीमजा निरवधिस्वादुचिन्मजा निखिलशक्ते जगन्मजा अमितविश्वक्रियामया शमितविश्वग्भजामया जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन द्विचतुष्कमिदं प्रभूतसारं पठतां वेङ्कटनायकप्रणीतं विषमेऽपि मनोरथः प्रदावन् न विघन्येत रथाङ्गदुर्यगुप्तः द्विचतुष्कमिदं प्रभूतसारं पठतां वेङ्कटनायकप्रणीतं विषमेऽपि मनोरथः प्रदावन् न विघन्येत रथाङ्गदुर्यगुप्तः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेशरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि स्वसङ्कल्पकलाकल्पैरायुधैरायुधेश्वरः जुष्टषोडशभिर्दिव्यैर्जुषतां वः परः पुमान् यतायत्तं जगच्चक्रं कालचक्रं च शाश्वतं पातु वस्तत्परं चक्रं चक्ररूपस्य चक्रिणः यत्प्रसूतिशतैरासन् रुद्राः परशुलाञ्छिताः स दिव्यो हेति राजस्य परशुः परिपातु वः हेलजा हेति राजेन यस्मिन् दैत्याः समुद्धृते शकुन्ता इव धावन्ति शकुन्तः पालजेतवः दैत्यदानवमुख्यानां दण्ड्यानां येन दण्डनं हेति दण्डेश दण्डोऽसौ भवतां दण्डयेद्विषः अनन्यान् वजभक्तानां रुन्धन्नाशामतङ्गजान् अनङ्कुशविहारो वः पातु हेतीश्वराङ्कुशः शम्भूय शलभाजन्ते यत्र पापानि देहिनां सपातु शतभक्त्राग्निर्हेतिर्हेतीश्वरस्य वः अविद्यां स्वप्रकाशेन विद्यारूपश्चिनत्ति यः ससुदर्शन निस्त्रिंशः सौतु वस्तत्वदर्शनं क्रियाशक्तिगुणो विष्णोर्यो भवत्यतिशक्तिमान् अकुण्ठशक्तिः सा शक्तिरशक्तिं पाररेतवः तारस्त्वं यस्य संस्थाने शब्दे च परिदृश्यते प्रभोः प्रहरणेन्द्रस्य पाञ्चजन्यः स पातु वः यं सात्विकमहङ्कारमामणन्त्यक्षसायकम् अव्याद्वश्चक्ररूपस्य तद्धनुष्यार्ङ्गधन्वनः आयुधेन्द्रेण येनैव विश्वसर्गो विरच्यते स वः सौदर्शनः कुर्यात् पाशः पाशविमोचनम् विहारो येन देवस्य विश्वक्षेत्रकृषीबलः व्यज्यते तेन सीरेण नासीरविजयोऽस्तु वः आयुधानामहं वज्रम् इत्यगीयत यः स वः अव्याद्धेति स वज्रोऽसा वदधीच्यस्ति सम्भवः विश्वसंहृतिशक्तिर्या विश्रुता बुद्धिरूपिणी सा वः सौदर्शनी भूयाद्गतप्रशमनी गता यात्यतिक्षोदशालित्वं मुसलो येन तेन वः हेतीशमुसलेनाशु भिद्यतां मोहमौसलं शूलिदृष्टमनोर्वाच्यो येन शूलयति द्विडः भवतां तेन भवतां त्रिशूलेन विशूलता अस्त्रग्रामस्य कृत्स्नस्य प्रसूतिं यं प्रचक्षते सोऽव्यात् सुदर्शनो विश्वम् आयुधैः षोडशायुधः
अस्त्रग्रामस्य कृष्णस्य प्रसूतिं यं प्रचक्षते सोऽव्यात् सुदर्शनो विश्वम् आयुधैः षोडशायुधः श्रीमद्वेङ्कटनाथेन श्रेयसे भूयसे सताम् कृतेदमायुधेन्द्रस्य षोडशायुधसंस्तुतिः श्रीमद्वेङ्कटनाथेन श्रेयसे भूयसे सताम् कृतेदमायुधेन्द्रस्य षोडशायुधसंस्तुतिः कवितार्किकसिंहारकल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि सहस्रादित्यसङ्काशं सहस्रवदनं प्रभुं सहस्रदं सहस्रारं प्रपद्येऽहं सुदर्शनं हसन्तं हारकेयूरमुकुटाङ्गतभूषणं भूषणैर्भूषिततनुं प्रपद्येऽहं सुदर्शनं स्राकारसहितं मन्त्रं पठन्तं शत्रुनिग्रहं सर्वदोषप्रशमनं प्रपद्येऽहं सुदर्शनं रणत्किङ्गिनिजालेन राक्षसघ्नं तमद्भुतं व्याप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनं हुङ्कारभैरवं भीमं प्रणतार्तिहरं प्रभुं सर्वदुष्टप्रशमनं प्रपद्येऽहं सुदर्शनं षट्कारान्तमनिर्देश्यं महामन्त्रेण संयुतं शुभं प्रसन्नवदनं प्रपद्येऽहं सुदर्शनं एतैः षड्विस्तुतो देव प्रसन्नो भगवान् हरिः रक्षां करोतु सर्वत्र सर्वत्र विजयी भवेत्। कवितार्किकसिंहाजकल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि मङ्गलं चक्रराजाय महनीयगुणाब्धये पद्मनाभकराम्बोज परिष्काराय मङ्गलम् काशीविप्लोषकाराय कल्याणगुणशालिने मालिप्रमथनायास्तु महाधीराय मङ्गलम् गजेन्द्रार्तिहराजास्तु ग्राहद्वेधात्वकारिणे दिनादीशतिरोधानकर्त्रे दीप्ताय मङ्गलम् चित्राकारस्वचाराय चित्रनिर्वृतिकारिणे नरकासुरसंहर्त्रे नानारूपाय मङ्गलम् चण्डास्त्रांचितदोर्दण्डखण्डितामरशत्रवे चामीकरणिभाङ्गाय चारुनेत्राय मङ्गलम् चैद्यासुरशिरोहर्त्रे चन्द्राह्लादकराय ते श्रीमते चक्रराजाय श्रितार्तिघ्नाय मङ्गलम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि सुदर्शनश्चक्रराजस्तेजो व्यूहो महाद्युतिः सहस्रबाहुर्दीप्ताङ्गः अरुणाक्षः प्रतापवान् अनेकादित्यसङ्काशः प्रोच्यज्वालाभिरञ्जितः सौदामिनीसहस्राभो मणिकुण्डलशोभितः पञ्चभूतमनोरूपो षट्कोणान्तरसंस्थितः हरान्तःकरणोद्भूतरोषभीषणविग्रहः हरिपाणिलसत्पद्मविहारारमनोहरः श्राकाररूपसर्वज्ञः सर्वलोकार्चितप्रभुः चतुर्दरसहस्रारश्चतुर्वेदमयोऽनलः भक्तचान्द्रमसज्ज्योतिर्भवरोगविनाशनः रेफात्मकोमकारश्च रक्षोऽसृग्रूषिताङ्गकः सर्वदैत्यग्रीवनालविभेदनमहागजः भीमदंष्ट्रोज्ज्वलाकारो भीमकर्मात्रिलोचनः नीलपद्मानित्यसुखो निर्मलश्रीनिरञ्जनः रक्तमाल्याम्बरधरो रक्तश्चन्दनरूषितः रजोगुणाकृतिशूरो रक्षः कुलयमोपमः नित्यक्षेमकरः प्राज्ञो पाषण्डजनखण्डनः नारायणाज्ञानुवर्ती नैकमान्तः प्रकाशकः बलिनन्दनदोर्दण्डखण्डनो विजयाकृतिः मित्रभावी सर्वमयो तमो विद्वंसकस्तथा
रजस्सत्त्वतमोद्भवर्ती त्रिगुणात्मा त्रिलोकदृक् हरिबाजा गुणोपेतो व्यजोक्षस्वरूपभाक् परमात्मा परम ज्योतिः पञ्चकृत्यपरायणः ज्ञानशक्तिबलैश्वर्यवीर्यतेजःप्रभामजः सदसत्परमः पूर्णो वाङ्मयो वरदोच्युतः जीवो गुरुर्हसो रूपो पञ्चाशत्पीठरूपकः मातृकामण्डलाध्यक्षो मधुध्वंसी मनोमजः बुद्धिरूपश्चित्तसाक्षी सारो हंसाक्षरध्वजः मन्त्रयन्त्रप्रभावज्ञो मन्त्रयन्त्रमजो विभुः त्रष्टाक्रियास्पदशुद्धो आधारश्चक्ररूपकः निराजुदोख्यसंरम्भः सर्वायुधसमन्वितः ओंकाररूपी पूर्णात्मा ओंकारस्साध्यबन्धनः ऐंकारो वाक्प्रदो वाग्मी श्रींकारैश्वर्यवर्धनः क्लींकारमोहनाकारो हुंफक्षोभणाकृतिः इन्द्रार्चितमनो वेगो धरणीभारणाशकः वीराराध्यो विश्वरूपः वैष्णवो विष्णुरूपकः सत्यव्रतः सत्यपरः सत्यधर्मानुषङ्गकः नारायणकृपाव्यूहतेजश्चक्रः सुदर्शनः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ब्रह्मोवाच चक्राम्बोजे समासीनं चक्राद्यायुधधारिणं चक्ररूपं महाविष्णुं चक्रमन्त्रेण चिन्तयेत् सर्वावजवसम्पूर्णं भजस्यापि भयङ्करम् उग्रं त्रिनेत्रं केशाग्निं ज्वालामाला समाकुलम् अप्रमेयमनिर्देश्यं ब्रह्माण्डव्याप्तविग्रहम् अष्टायुधपरीवारम् अष्टापदसमद्युतिम् अष्टारचक्रमत्युग्रं संवर्ताग्निसमप्रभम् दक्षिणैर्बाहुभिश्चक्रमुसलाङ्कुशपत्रिणः तथानं वामतः शङ्खचापपाशगताधरम् रक्ताम्बरधरं देवं रक्तमाल्योपशोभितं रक्तचन्दनलिप्ताङ्गं रक्तवर्णमिवाम्बुदं श्रीवत्सकौस्तुभोरस्कं दीप्तकुण्डलधारिणं हारकेजूरकटकशृङ्खलाद्यैरलङ्कृतं दुष्टनिग्रहकर्तारं शिष्टानुग्रहकारिणम् एवं सौदर्शनं नित्यं पुरुषं हृदि भावयेत् सौलभ्यचूडामण्याख्यं मया भक्त्या समीरितं चूडायुक्तं त्रिसन्ध्यायां यः पठेत् स्तोत्रमुत्तमं भयञ्च न भवेत् तस्य दुरितं च कदाचन जले वापि स्थले वापि चोरदुःखमहापदी सङ्ग्रामे राजसम्मर्दे शत्रुभिः परिपीडिते बन्धने विगले वापि सङ्कटेऽपि महाभये यः पठेत् परया भक्त्या स्तोत्रमेतज्जितेन्द्रियः सर्वत्र च सुखी भूत्वा सर्वान् कामानवाप्नुयात्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।